अस्य श्रीरामरक्षास्तोत्रमहामन्त्रस्य बुधकौशिकऋषिः श्रीसीतारामचन्द्रो देवता अनुष्टुप्छन्दः सीताशक्तिः श्रीमतु हनुमान् कीलकम् श्रीरामचन्द्रप्रसादफलसिद्ध्यर्थे रामरक्षास्तोत्रपारायणे जपे विनियोगः ध्यायेदाजानुबाहुं धृतशरधनुषं बद्धपद्मासनस्थं पीतं वासोवसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढसीतामुखकमलमिलल्लोचनं नीरदाभम् नानालङ्कारदीप्तं दधतमुरुजटामण्डलं रामचन्द्रम् चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसा महापातकनाशनौ ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपेतं जटामकुटमण्डितं सासितूढधनुर्बाण पाणिनक्तं चरान्तकम् स्वलीलया जगत्रातु माविर्भूतमजं विभो रामरक्षां पठेत् प्राज्ञः पापग्नीं सर्वकापदां शिरो मे राघवः पातु फालं दशरथात्मजः कौसल्ये ज्योतिषो पातु विश्वामित्रप्रियश्रुति ध्यानं पातु मखत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः स्कन्धौ दिव्यायुधः पातु भुजौ भग्नीशकार्मुकः करौ सीतापतिः पातु हृदयं जामदग्न्यजितु मध्यं पातु करध्वंसी नाभ्यो जाम्बवदाश्रयः सुग्रीवेशः कटी पातु शक्तिनी हनुमत्प्रभुः ऊरू रघोत्तमः पातु रक्षः कुलविनाशकृत् जारुणी सेतुकृत् पातु जङ्घे दशमुखान्तकः पादौ विभीषणस्तीरः पातु रामोऽखिलं वपुः एतां रामबलोपेतां रक्षां यः सुकृती पठेत् सचिराजुसुखी पुत्री विजयी विनयी भवेत् आहातालभूतलं व्योम चारिणश्चद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैः भुक्तिं च विन्दति जगज्जयित्रैकमन्त्रेण रामनाम्नाभिरक्षितं यः कण्ठे धारयेत् तस्य करस्थागा सर्वसिद्धजः वज्रपञ्जरनामेदौ यो रामकवचं स्मरेत् अव्याहताज्ञः सर्वत्र लभते जयमङ्गलम्
आदिष्टवान् यथा स्वप्ने राम रक्षामि मां वरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः आरामः कल्पवृक्षाणां विरामः सकलापदाम् अभिरामस्त्रिलोकानां रामः श्रीमांसनः प्रभुः तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीकविशालाक्षौ चीरकृष्णाजिनाम्बरौ फलमूलसिनौ दातौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथश्चैतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मतां रक्षकुलनिघण्टारौ त्रायेतान्नो रघुत्तमौ आत्तसत्यधरुषा विषस्पृशा वक्षजा सुकरिशङ्गसङ्गिनौ रक्षणाय मम राम लक्ष्मणा वक्रतः पथि सदैव गच्छता सन्लद्धः कवची खड्गी चापबाणधरो युवा गच्छन् ममाग्रतो नित्यं रामः पातु स लक्ष्मणः रामो दाशरथिः शूरो लक्ष्मणानुचरो बली काकुत्सः पुरुषः पूर्णः कौसल्येयो रघुत्तमः वेदान्तवेद्यो जिज्ञेशः पुराणपुरुषोत्तमः जानकीवल्लभः श्रीमान् अप्रमेयपराक्रमः इत्येतानि जपेन्नित्यं मद्भक्तश्रद्धजान्वितः अश्वमेधादिकं पुण्यो सम्प्राप्नोति न संशयः रामं दूर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ति नामभिर्दिव्यैः न ते संसारिणो नराः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्सं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताया पतये नमः। श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम शरणो भव राम राम श्रीरामचन्द्र चरणौ मनसा स्मरामि श्रीरामचन्द्र चरणौ वचसा गृह्णामि श्रीरामचन्द्र चरणौ शिरसा नमामि श्रीरामचन्द्र चरणौ शरणौ प्रपद्ये। माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालुः नान्यो जाने नैव जाने न जाने
दक्षिणे लक्ष्मणो यस्य वामी च जनकात्मज पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरदं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये पूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् अपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामो भूयो भूयो नमाम्यहम् वर्जनं भवबीजानहमर्जनं सुखसम्पदाम् तज्जनं यमदूतानां राम रामेति गर्जनं रामो राजमणिः सदा विजयते रामो रमीशं भजे रामेणाभिगता निशाचरजमो रामाय तस्मै नमः रामान्नास्ति पराजनं परतरं रामस्य दासोऽस्म्यहम् रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने श्रीराम नाम वरानन बोल नम इति इति श्री बुधकौशिकमुनि विरचितं श्रीरामरक्षास्तोत्रं सम्पूर्णम्। जय बोलो श्री रामचंद्र भगवान की।